श्रीदेव्याः कवचम्। अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठङ्गत्वेन पाठे विनियोगः। ॐ नमश्चण्डिकाय। मार्कण्डेय उवाच ॐ यदि गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्य कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्याष्टकवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् अश्वं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि अस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान् संशयः प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुणासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामवयाय च धारिन्त्यायुधानीतं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्री अग्ने आमग्निदेवतां दक्षिणे वतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्तात् वैष्णवी तथा एवं दशदिशो रक्षेत् चामुण्डा शववाहना जया मे जागृता पातु विजया पातु पृष्ठतः अजिता पामपार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतनी रक्षेत् उमा मूर्धनि विवस्थिता मालाधरी ललाटे च भ्रुवोर्रक्षेत् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयोद्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे च मृतकला जिह्वायां च सरस्वती तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वैकण्ठे नलिकां नलकूबरी स्कन्दयो खड्गिनी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डनी रक्षेत् अम्बिका चाङ्गुलीषु च नखाङ्क्षूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जाननी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयो नारसिंही च पादपृष्ठे तु तयसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तरवासिनी नखान् दृष्टाङ्कराली च केशांशैवोर्धकेशनी रोमकूपेषु कौबेरी तु चम्पाकीश्वरी तथा रक्तमज्जावशामाशान् अस्थिमेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी
पद्मावती पद्मकोशे कफे चूड़ामणिसथा ज्वालामुखी नखाज्ज्वाला भेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्ष्ये छायां क्षत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष्यन् मे धर्मधारिणी प्राणापानरुथाभ्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च कृणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षे चण्डिके पुत्रान् रक्षेन्महालक्ष्मी मेर्भार्यां रक्षतु भैरवी पन्थानं शुभथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वतः स्थितः रक्षाहीनमिति स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदि चेच्छुभयात्मना कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजया सर्वकामिकाः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरीमतुलं प्राप्यते भूतले पुमान् निर्भयो जायते मर्त्याः संग्रामे च पराजिता यत्रैलोक्ये तु भवेत् पूज्या कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्यस्य पराजितः जीवेत् वर्षतं साग्रमवमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे दूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्यं चापि यद्विषम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अंतरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवैतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनास्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद् राज्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्ततीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते स्वशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकीं देहान्ते परमं स्थानं यस्सुररपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते लभते परमं रूपं शिवेन सह मोदते हरि ओं श्री दुर्गार्पणमस्तु इति देव्याः कवचं सम्पूर्णम्।